गणेशादेव गौरीपुत्र विनायक भक्तवासं सदे नित्यम् आयुत्कामात् सिद्धये प्रथमवक्रतुण्डश्च अनन्तपुतीयकम् पुतीयकुशपिकाशं गजवक्त्रं चतुर्थं लम्बोदरं पञ्चमं षष्ठविघ्नेश षष्ठवदनराजनं धूम्रवर्णं तदासम् ॐ हालचन्द्रश्च दशमस्तु विनायकम् एकादश गणपति द्वादशं तु गजाननम् आदशेतानि नामानि त्रिशतेन पठेन रजविघ्नभयं तस्य सर्वसिद्धिकरो प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेन गणपति सोतं सर्वविघ्नानां प्लवे सर्वसरेण सिद्धि च लभते रातसंशया अष्टभ्यववेश समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकटनाशकं श्रीगणपति स्तोत्रं सम्पूर्णम्।